जय श्री कृष्ण। अथ चतुर्थोऽध्याय ज्ञानकर्म संन्यासयोग। श्रीभगवानुवाच इमो विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नश्च परन्तप एवायं मया तेद्य योगो प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। श्रीर्जुनोवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीया त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि नित्यं नित्या परन्तप अजोऽपि शन्यजायात्मा भूतनानि स्वरूपिशन् प्रकृतिं स्वामितिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृता धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सार्जुनः निदितरागभयक्रोध मन्मया मामुपाश्रितः बहवो ज्ञानतपसा उता मद्भावमागतः ये यथा मां प्रपद्यन्ते तंस्तथैव भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्मणा सिद्धि यजन्त इह देवताः क्षिप्रं हि मानसे लोके सिद्धिर्भवति कर्मजा चातुर्वर्णं मया सृष्टं पुनः कर्म विभागसः तस्य कर्मारमभिमा वेद्य कर्तारमव्ययं न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मायोऽभिजानाति कर्म भिन्नः स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मेव तस्मात् त्वं पूर्वे पूर्वोत्तरं कृतं किं कर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्मयोऽप्यश्येद कर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत् महापुरुषकात् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानानिग्धं कर्माणं तमाहुः पण्डितं बुधः त्यक्त्वा कर्मफलासङ्गः नित्यतृप्तो निराशयः कर्मण्यपि प्रकृतोऽपि नैव किञ्चित् करोति सः कर्मण्य निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। जय योगेश्वर।